ॐ श्रीकृष्ण परब्रह्मणे नमः ॐ श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता चतुर्थोऽध्यायः चतुर्थोऽध्यायः ज्ञानकर्म संन्यासयोगः श्रीभगवानुवाच श्रीभगवानुवाच श्रद्धा वा लभते ज्ञानम् श्रद्धा वा लभते ज्ञानम् तत्परः संयतेन्द्रियः तत्पर संयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अचिरेणाधिगच्छति श्रद्धा वा लभते ज्ञानं तत्परः संयतेन्द्रियः श्रद्धा वाल्लभते ज्ञानं तत् परसंयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति श्रद्धा वाल्लभते ज्ञानं तत् परसंयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्ति मचिरेणाधिगच्छति श्रद्धा वा लभते ज्ञानन्त परसंयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्ति मचिरेणाधिगच्छति श्रद्धानश्च संशयात्मा विनश्यति अग्नश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परो न सुखं संशयात्मनः न सुखं संशयात्मनः अग्न्यश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परो न सुखं संशयात्मनः अग्नश्चाश्रद्धधानश्च संशयात्मा विनश यल्लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्त कर्माणम् योगसन्न्यस्त कर्माणम् ज्ञानसञ्चिन्न संशयम् ज्ञानसञ्चिन्न संशयम् आत्मवन्तन्न कर्माणि ത്മവതർമാണി നിബധന്തി ധനഞ്ജയാബന്തിജയാണം ജാന സിന്ന സംശയം योगसन्न्यस्त कर्माणम् ज्ञानसञ्चिन्न संशयम् आत्मवन्त कर्माणि निबध्नन्ति धनञ्जया आत्मवन्त कर्माणि निबध्नन्ति धनञ्जया योगसन्न्यस्त कर्माणं संशयम् योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्त कर्माणि निबध्नन्ति धनञ्जया आत्मवन्तं कर्माणि निबध्नन्ति धनञ्जया योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जया योगसन्न्यस्तकर्माणि तस्मादज्ञानसम्भूतम् तस्मादज्ञानसम्भूतम् ऋत्स्थं ज्ञानासिनात्मनः ऋत्स्थं ज्ञानासिनात्मनः चित्वैनं संशयै योगम् चित्वैनं संशयै योगम् आतिष्ठोतिष्ठ ष्ठ भारत आतिष्ठोतिष्ठ भारत तस्मादज्ञानसम्भूतम् ऋत्स्थम् ज्ञानासिनात्मनः तस्मादज्ञानसम्भूतम् ऋत्स्थम् ज्ञानासिनात्मनः चित्वैनं संशयै योगमातिष्ठो चित्वैनं संशयै योगमातिष्ठतिष्ठ भारत तस्मादज्ञानसम्भूतं रुत्स्थं ज्ञानासिनात्मनः चित्वैनं संशयै योगमातिष्ठतिष्ठ भारत कस्मादज्ञानसम्भूतम् ज्ञानासिनात्मनः चित्त्वैनं संशयै योगमातिष्ठो तिष्ठभारत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवत् ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रीकृष्णार्जुन संवादे ज्ञानकर्म नाम चतुर्थोऽध्यायः ज्ञानकर्म नाम तुतो ध्याया हरि ओम तत्सत हरि ओम तत्सत